जलबिम्बाय विधिमहे मीनरूपाय धीमहि तन्नो जलं प्रचोदयात्। ओं जलबिम्बाय विधिमहे मीनरूपाय धीमहि तन्नो जलं प्रचोदयात्। गंगेश्च जमुने शैवं गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलस्मिने सन्निधे कुरुक्षेत्रे गया गंगा प्रभासो पुष्करणी चंगितानि पुनदैध्यानि। ओं नमो पंचदिनात्मक हरिवंश पाठ पठनं श्रवणे उद्यापन दिवसे पूजा कर्मणे जलाभिमंत्रणे सोम पूजा मंडप द्रव्याणि पवित्रं करणे विनियोगम्। ओं अपवित्रो पवित्रवांग सर्ववस्तुं विवाहम् जस्मरन्ति पुण्डरीकाख्यो सर्वाभ्यन्तर शुचि पापोऽहं पापकर्माहं पापात्मा भवसंभव त्रैमं विरूपाख्यं सर्वो पाप हरो हरि सर्वो क्लेश हरो हरि सर्व दुःख हरो हरि सर्वं व्याधि हरो हरि सर्व रोग हरो हरि महापातकनाशनम्। ॐ मतसे कुसुमश्यामं पदमाख्यं अपितवासस्योः कदम्ब मणिनम कृष्ण ध्यायतमस्ति दुर्गति चन्दनस्य महापुण्य पवित्र पापनाशनं आपदे हरते नित्य लक्ष्मी वसति सर्वदा। हरि ओम करमं आरंभ श्री शुभाय भवन्तु मायन्तु यजमानस्य दुरितक्षयकारकं वरण्ये वरदं शुभं।